ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಸರ್ವ ಸಮಸ್ತ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ಗೆ ಸರ್ವರಿಗೂ ಪ್ರೀತಿಯ ಸ್ವಾಗತ. ಪುಬ್ಬ ನಕ್ಷತ್ರ 2ನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ ಸಂಸ್ಥಾನಸ್ಥಾನದೋ ಧ್ರುವಃ ಪರದ್ಧ್ಯಃ ಪರಮಸ್ಪಷ್ಟ ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ವ್ಯವಸಾಯೋ ವ್ಯವಸ್ಥಾನಃ
संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः
परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्ध्यः परमस्पष्टा स्तुष्टः
पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा
स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः
पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा स्तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टा ಸ್ತುಷ್ಟಃ ಪುಷ್ಟಃ ಶುಭೇ ಕ್ಷಣಃ. ಈ ಎಲ್ಲಾ ಶ್ಲೋಕಗಳನ್ನು ದಿನನಿತ್ಯ ಅಭ್ಯಾಸ ಮಾಡುತ್ತಾ ನಿಮ್ಮ ಬಂಧು ಬಾಂಧವರೊಂದಿಗೆ ಈ ವಿಡಿಯೋನ ಹಂಚಿಕೊಳ್ಳಿ. ಈ ವಿಡಿಯೋನ ನೋಡ್ತಾ ಇರುವಂತ ಎಲ್ಲರೂ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಕಮೆಂಟ್ ಮಾಡಿ. ಹೊಸದಾಗಿ ನೋಡ್ತಾ ಇದ್ರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ನ ಮಾಡ್ಕೊಳ್ಳಿ. ಧನ್ಯವಾದಗಳು. ನಮಸ್ಕಾರ. ಸರ್ವೇ ಜನಾಃ ಸುಖಿನೋ ಭವಂತು. ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು.